नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः नवदेहली तस्य अनौपचारिक संस्कृत शिक्षण केंद्रम्। अत्र संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रमः प्रथमा दीक्षा भवतां सर्वेषां हार्दं स्वागतम्। वाक्य व्यवहार पुस्तकस्य प्रथमं स्तबकं वयं पूर्वं पठितवन्तः। गतवर्गे द्वितीय स्तबकस्य प्रथमं पाठं वयम् आरम्भं कृतवन्तः। प्रथमपाठस्य प्रारम्भं कृतवन्तः। बालकः देवालयः गच्छति। बालकः देवालयः गच्छति। बालकः देवालयं गच्छति। जनकः कार्यालयः गच्छति। जनकः कार्यालयं गच्छति। अत्र किञ्चित् अहम् उदाहरणरूपेण दर्शयामि। भक्तः देवालयः गच्छति। कः वदति वाक्यम्? अहं वदामि। कृपया वदतु। भक्तः संजय महोदय वदतु। कोकिला महोदय वदतु। सम्यक् अस्ति। भक्तः देवालयः गच्छति। द्वितीया विभक्ति भक्तः देवालयं गच्छति। अत्र द्वितीया विभक्तिः। छात्रः विद्यालयं गच्छति। पिता कार्यालयं। कोकिलाजी पर्याप्तम्। अत्र द्वितीया विभक्तिः इति वक्तव्यं नास्ति। द्वितीया विभक्तिः इति पदं वक्तव्यं नास्ति, केवलं वाक्यं। संजय महोदय। छात्र विद्यालयं गच्छति। पर्याप्तं। सुन्दरं। बहु उत्तमं। कार्यालयं गच्छति। पर्याप्तम्। अनिता महोदय, अनिता सेलाडिया। पिता कार्यालयं गच्छति। सुन्दरं। चतुर्थं वाक्यं। वैद्यः चिकित्सालयं गच्छति। सुन्दरं। बहु उत्तमं। राधा महोदय। बालकः उद्यानं गच्छति। बालकः उद्यानं गच्छति। प्रवीणा परेख महोदय। अनन्या महोदय। वृद्धा मालां जपति। सुन्दरं। वाक्यं। युवकः वाटिकां गच्छति। वाटिका ट अत्र मुद्रणदोषः अस्ति। वाटिकां गच्छति। वाटिकां गच्छति। असावरी महोदय। असावरी महोदय। बीना पटेल, बीना महोदय। दिखाई नहीं दे रहा है सर। आशावरी महोदय वदतु। दिखाई नहीं दे रहा है। महिला नदी।
महिला नदीं गच्छति। सुन्दरं, बहु उत्तमम्। महिला नदीं गच्छति। महिला कुत्र गच्छति? महिला नदीं महिला गच्छति। नदीं गच्छति। महिला नदीं गच्छति। महिला कुत्र गच्छति? महिला नदीं गच्छति। भक्तः कुत्र गच्छति? भक्तः देवालयं गच्छति। भक्तः देवालयं गच्छति। भक्तः कुत्र गच्छति? देवालयं गच्छति। भक्तः देवालयं गच्छति। भक्तः कुत्र गच्छति? भक्तः देवालयं गच्छति। छात्रः कुत्र गच्छति? विद्यालयं गच्छति। सुन्दरं। पिता कार्यालयः। पिता कुत्र गच्छति? कार्यालयं गच्छति। वैद्यः चिकित्सालयः। वैद्यः कुत्र गच्छति? वैद्यः चिकित्सालयं गच्छति। सुन्दरं। स्पष्टम् अभवत्? कः कः कुत्र कुत्र गच्छति? एकम् एकं शक्नुमः, वदामः। देवालयः देवालयं, छात्रालयः छात्रालयं, विद्यालयः विद्यालयं, वाटिका वाटिकां, नदी नदीं, ग्रामः ग्रामः। कः कुत्र कुत्र गच्छति? भक्तः देवालयं गच्छति। सुन्दरं। महिला नदीं गच्छति। हाँ, सुन्दरं। धर्मेन्द्र महोदय, कः कुत्र गच्छति? बालकः विद्यालयं गच्छति। सुन्दरम्। आशावरी महोदय, छात्रः विद्यालयं गच्छति। सुन्दरं, बहु उत्तमम्। सिद्धि महोदय, कः कुत्र गच्छति? वैद्यः चिकित्सालयं गच्छति। सुन्दरं, बहु उत्तमं। वैद्यः चिकित्सालयं गच्छति। हाँ, अन्यत् वाक्यं कः वदति? आम् आचार्य। अहं वचामि। हाँ, वदतु कृपया। कृषकः ग्रामं गच्छति। धनिकः वित्तकोशं गच्छति। बालकः करदीपः स्वीकरोति। सुन्दरं। बालकः करदीपकं करदीपं। सुन्दरं सुन्दरं। धन्यवादः। अन्यत्? मारिया। अहं वदामि वा महोदय? वदतु। आमाम्। उद्यानं गच्छति। वदतु। वदतु। माता पुत्रम् आह्वयति। हाँ, देखिए, अभी मैंने आपको उदाहरण दिए थे। गच्छति गच्छति पदम स्वीकृत्य वाक्यानुवदन्तु। प्रथमं गच्छति। कः कुत्र गच्छति? मारिया महोदय, वदतु वाक्यं वदतु। आवाज आती है? आमाम् आम्, आगच्छति, वदतु। सिंहः वनं गच्छति। सुन्दरं। सिंहः वनं गच्छति। कृषकः ग्रामं गच्छति। उत्तमं, बहु सुन्दरम्। अध्यापकः पुस्तकालयं गच्छति। समीचीनं। कृतिका महोदय, स्वागतम्। कृषकः ग्रामं गच्छति।
हाँ उत्तमम्। अन्यत् कः कुत्र गच्छति इतोपि वाक्यानि, त्रीणि वाक्यानि। सचिवः कार्यालयं गच्छति। सुन्दरम्। इतोपि वाक्यं, नूतनं वाक्यं स्वेच्छया। पुस्तकम् अस्ति, पुस्तकात् बहिः नूतनं वाक्यं। नेहा महोदय वदतु। धनी अध्यापकः ग्रन्थालयं गच्छति। सुन्दरं। भक्तः मन्दिरं गच्छति। सुन्दरं, बहु उत्तमम्। आपणिकः आपणीं गच्छति। छात्रा गृहं गच्छति। आश्रमं गच्छति। पूजकः देवं गच्छति। उत्तमम्। एकमेकं नाम अहं स्वीकरोमि, नाम स्वीकरोमि। अत्र चैट् बाक्स् मध्ये नाम स्थापयन्तु। चैट् बाक्स् मध्ये लेखनं सर्वे जानन्ति खलु? अहं लिखन्तु, अहं तत्र चैट् बाक्स् मध्ये क्रमशः अहं वदामि। अत्र नाम लिखन्तु चैट् बाक्स् मध्ये। कः वदति? यदि सब इकट्ठा बोलेंगे तभी कोलाहलः भवति, किसी की भी आवाज ठीक से रिकॉर्ड नहीं होगी। वर्ग हमारा रिकॉर्ड हो रहा है और सब यदि इकट्ठा बोलेंगे किसी की भी आवाज ठीक से रिकॉर्ड नहीं होगी। अत्र नाम स्थापयन्तु, अहं सर्वेभ्यः अवसरं ददामि। हाँ, अमित महोदय। अर्चकः देवम् अर्चति। कः कुत्र गच्छति? गच्छति पदं स्वीकृत्य वाक्यम्। उत्तमः प्रयत्नः, किन्तु गच्छति इति आवश्यकम्। अर्चकः देवालयं गच्छति। सुन्दरं, बहु उत्तमम्। अत्र चैट् बाक्स् मध्ये नाम लिखन्तु। चैट् बाक्स् मध्ये यः वक्तुम् इच्छति नाम लिखतु, अहं तस्मै अवसरं ददामि। जाई पंडित महोदय। कः कुत्र गच्छति? जननी आपणं गच्छति। सुन्दरं, जननी आपणं गच्छति। मंजुला महोदय। हम आचार्य। भिक्षुकः बौद्धविहार गच्छति। पुनः एक बार। भिक्षुकः बौद्धविहारं गच्छति। सुन्दरं, बहु उत्तमं। भाविनी महोदय। बालिका वाटिकां गच्छति। सुन्दरं। संजय महोदय। विक्रयिक आपणं गच्छति। सुन्दरं, बहु उत्तमं। स्वेच्छया एकं वाक्यं वक्तुं शक्नोति वा? पुस्तकम् अस्ति, पुस्तकात् बहिः व्यावहारिकम् एकं वाक्यं। कः कुत्र गच्छति? आचार्यः मन्दिरम् आश्रमं गच्छति। सुन्दरं, बहु उत्तमं। पूर्वा महोदय। गृहिणीं पाकं गच्छति। पाकं गच्छति? गृहिणी पाकशालां गच्छति। हाँ, उत्तमं। गृहिणी पाकशालां गच्छति। समीचीनम्। राधा महोदय। सर मैं बोलूं? अत्र चैट् बाक्स् मध्ये नाम लिखतु, यः वक्तुम् इच्छति। अस्तु, राधा महोदय वदतु। कृषकः गोशालां गच्छति। कृषकः गोशालां गच्छति। मीना महोदय। मीना रावल। जननी महानसं गच्छति। जननी महानसं गच्छति। श्रीमान धर्मेंद्र महोदय। आचार्य। कः कुत्र गच्छति? वाक्यम्। हनुमानः श्रीलंकां गच्छति। हाँ, पवनपुत्रः श्रीलंकां गच्छति अथवा आञ्जनेयः श्रीलंकां गच्छति। वदति महोदय। हाँ, भारती महोदय। हाँ, जननी कथा श्रवणं गच्छति। हाँ, जननी सत्संगं गच्छति। सत्संग। हाँ,
आश्रमं मंदिरं कथास्थानं सत्संगं हाँ, गच्छति। हाँ। सुंदर। हाँ, अन्य कः वदति? सक्षन्दा महोदय, स्वागतम्। रामः वनं गच्छति। रामः वनं गच्छति। मीता महोदय। आम् आचार्य। वैद्या चिकित्सालयं गच्छति। सुंदरम। नेहा महोदय। बालिका क्रीडाङ्गणं गच्छति। हाँ, उत्तम। बीना महोदय, 1 2 3 वाक्यानि वदन्तु शीघ्रं शीघ्रं। कृष्णः मथुरां गच्छति। सुंदरम। सुरेश महोदय, हर्ष। उद्यानं गच्छति। सुंदरम। मिली महोदय। सैनिकः गृहं गच्छति। अत्र चैट बॉक्स मध्ये नाम लिखन्ति, एकवारं लिखन्तु, अहं पर्यायेण अवसरं ददामि। हर्ष, 3 वारं भवान् लिखितवान् अस्ति, 3 वारम् आवश्यकता नास्ति, अहं क्रमशः पश्यामि, सर्वेभ्यः अवसरं ददामि। एकवारं लिखति, क्रमशः अवसरः सर्वेषां कृते भवति। भारती महोदय। आम् सर। वाक्यम्। गीता महोदय। हाँ, भारती महोदय वदतु। स्वागतम्। हाँ। बालिका कुत्र गच्छति? बालिका उद्यानं गच्छति। सुंदरम, बहु उत्तमम्। सुमति महोदय। भवती भवनं गच्छति। उत्तमम्। अनन्या महोदय। बालकः कुत्र गच्छति? बालकः स्नानगृहं गच्छति। समीचीनम्, उत्तमम्। रश्मि महोदय। आम्, रामः अयोध्यां गच्छति। बालकः नगरं गच्छति। सुंदर। छात्रः विद्यालयं गच्छति। समीचीनम्। एवं 5 वाक्यानि भिन्न भिन्नानि। अहम् आपणं गच्छामि, बालकः क्रीडाङ्गणं गच्छति, छात्रः विद्यालयं गच्छति, जनकः कार्यालयं गच्छति, भक्तः देवालयं गच्छति, सचिवः सचिवालयं गच्छति। कः कुत्र कुत्र गच्छति इति वाक्यं वयं वदामः। आम् आचार्य। जननी पाकशालां गच्छति, कृषकः गोशालां गच्छति, गृहिणी नदीं गच्छति, गृहिणी नदीं गच्छति। हाँ, पुल्लिंग स्त्रीलिंग नपुंसकलिंग शब्दानां प्रयोगं कृत्वा वाक्यानि। अस्तु। पठति। अध्यापकः ग्रन्थः। अध्यापकः ग्रन्थं पठति। अध्यापकः ग्रन्थः। अध्यापकः ग्रन्थं पठति। ग्रन्थः ग्रन्थम्। कोशः। कोशः इत्युक्ते शब्दकोशः। छात्रः कोशं पठति। कोशः कोशम्। लेखकः निबन्धः। लेखकः निबन्धं पठति। पुत्रः पाठः। पुत्रः पाठं पठति। ग्रन्थः ग्रन्थं। पाठः पाठं। निबन्धः निबन्धः निबन्धं। लेखः लेखं ग्रन्थः ग्रन्थं ग्रन्थम्।
एवं परिवर्तनं कृत्वा वाक्यानि अत्र बालकः श्लोकः पठति बालकः श्लोकं पठति बालकः वेदं पठति बालकः वेदं पठति बालकः पाठं पठति बालकः श्लोकं पठति बालकः निबन्धं मन्त्रं पठति बालकः ग्रन्थं पठति ग्रन्थं पठति बालकः ग्रन्थं पठति हाँ, बालकः ग्रन्थं पठति। बालकः कं पठति मारिया महोदया? बालकः श्लोकं पठति बालकः कं पठति बालकः कं पठति बालकः निबन्धं पठति सुंदरम। हाँ, लता देसाई, लता महोदया, बालकः कं पठति? बालकः वेदं पठति सुंदरम। लेखिता महोदया, बालकः कं पठति? बालकः पाठं पठति सुंदरम। मयूरी महोदया, बालकः कं पठति? बालकः ग्रन्थं पठति निर्मला महोदया, बालकः कं पठति? बालकः निबन्धं पठति बालकः निबन्धं पठति। ग्रन्थः ग्रन्थं, निबन्धः निबन्धम् एवं पुल्लिंग शब्दस्य प्रयोगं कृत्वा वाक्यानि वदन्ति वा? कः वदति वाक्यं? हाँ, चैट बॉक्स मध्ये नाम लिखन्तु। अनन्या महोदया वदतु। बालकः कादम्बरीं पठति कादम्बरी पुल्लिंग शब्दः, उत्तमः प्रयत्नः, किन्तु पुल्लिंग शब्दः प्रथमः। ग्रन्थः ग्रन्थं, निबन्धः निबन्धं, पाठः श्लोकः, मन्त्रः। हाँ, राधा महोदय स्वागतम्। बालकः मन्त्रं हाँ, बालकः समाचारं पठति सुंदरम, समाचारं पठति। निर्मला महोदया। आम् आचार्य बालकः ग्रन्थं पठति बालकः समाचारपत्रं पठति सुंदर। चैट बॉक्स मध्ये नाम स्थापयन्तु। कः वदति वाक्यं? प्रवीण। अमित महोदय। बालकः पत्रिकां पठति सुंदरम, उत्तमः प्रयत्नः। प्रथमं पुल्लिंग शब्दं स्वीकुर्मः। कौमुदी पठति महिला कौमुदी पठति पुल्लिंग शब्द बालकः रामायणं पठति हाँ, सुंदरम, रामायणं पठति। बालकः निर्देशं पठति निर्देशं पठति। लता महोदया। अध्यापकः कालिदासं पठति सुंदरम। वैष्णवी महोदया। जाई पंडित महोदया। सचिवः पंजिका पठति उत्तम। सर मैंने माइक ऑन नहीं किया था करो तो अधुना। सर ये आएगा वृत्तपत्रं बालकः वृत्तपत्रं पठति वृत्तपत्रं नपुंसकलिंगे अस्ति। अच्छा बालकः मन्त्रं पठति सर सुंदर। अहं वदामि आचार्य।
आमां वदतु, महोदय वदतु। पुत्रः वार्तां पठति। सुन्दरं। कोकिला महोदय वदतु। प्रशान्तः पुस्तकं पठति, प्रशान्तः श्लोकं पठति, सुन्दर। प्रशान्तः गीतां पठति। उत्तमं। मीना रावल, मीना महोदय वदतु। छात्रः क्रीडाङ्गणं गच्छति। उत्तमं। सीता कथा, सीता कथा सीतां पठति। पठति। सीता भगवद्गीता, सीता भगवद्गीतां पठति। पठति। सीता वार्ता, सीता वार्तां पठति। सीता भाषां, सीता पत्रिका, सीता पत्रिकां पठति। कथा कथां, वार्ता वार्तां, भगवद्गीता भगवद्गीतां, भाषा भाषां, पत्रिका पत्रिकां, कथा कथां, कथां। कः किं किं पठति? कौमुदी मुदी, कादम्बरी कादम्बरी। आवाज थोड़ा मेटालिक आ रहा है। रुक रुक के आ रही है। क्षम्यतां, मध्ये दूरवाणी कारणेन व्यवधानम् अभवत्। कथा कथां, वार्ता वार्तां, भगवद्गीता भगवद्गीतां, भाषा भाषां, पत्रिका पत्रिकां। कः किं किं पठति? वाक्यानि। सीता संजय सीता भगवद्गीतां पठति। हाँ, नाम परिवर्तनं शक्यते। सीता स्थाने राजेशः, मीता, प्रवीणा, बालकः, छात्रः, युवकः, महिला, नाम परिवर्तनं शक्यते। छात्रा वार्तां पठति। सुन्दरं। छात्रा वार्तां पठति, छात्रः वार्तां पठति। महिला भगवद्गीतां पठति। महिला भगवद्गीतां पठति। उत्तमम्।
इतोपि वाक्य अध्यापिका वार्तां पठति। सुंदरम। इतोपि बालिका पठति। बालिका राधा जी। बालिका कथां पठति। सुंदरम। गीता महोदय। जनकः उपनिषदं पठति। हाँ, जनकः उपनिषद ग्रंथम पठति। छात्रः संस्कृतं पठति। सुंदरम। सोनल जी। महिला संगीत विद्यां पठति। हाँ, महिला संगीत विद्यां पठति। इतोपि वाक्यानि कः किं किं पठति। हाँ, बीना पटेल। बीना जी। सीता कादम्बरीं पठति। सुंदरम। बहु उत्तम। संस्कृतं पठति। उत्तमम्। सखी पत्रिकां पठति। सखी पत्रिकां पठति। सर प्रिस्क्रिप्शन को क्या कहते हैं? निर्देश, सूचना। रुग्णः निर्देशं पठति। हाँ, अथवा विवरणम् इत्यपि वक्तुं शक्नुमः। इतोपि कः वदति वाक्यानि? हाँ, पुनः एकवारम्। अहं भगवद्गीतां पठामि। अहं भगवद्गीतां पठामि। उत्तमम्। गीता निबन्धं पठति। सुंदरम्। इतोपि अहं मेघदूतं पठामि। हाँ, उत्तमम्। इतोपि जननी मंत्रं पठति। जननी मंत्रं पठति। अहम् अष्टाध्यायी पठामि। सुंदरम्। इतोपि वाक्यानि? वयं हनुमान चालीसां पठामः। वयं हनुमान चालीसां, हनुमत् चालीसां पठामः। सुंदरम्। अहं संगीत विद्यां पठामि। अहं संगीत विद्यां पठामि। सुंदरम्। हाँ, इतोपि कः किं किं पठति? लिपिकः वार्षिक पत्रिकां पठति। हाँ, सुंदरम्। वार्षिक पत्रिकां पठामि। लिपिकः पठति। सुंदरम्। रमा विवाह पत्रिकां पठति। हाँ, उत्तमम्। रमा विवाह पत्रिकां पठति। वार्ता पत्रिका, वार्षिक पत्रिका, विवाह पत्रिका। मंत्री शपथपत्रं पठति। हाँ, मंत्री शपथपत्रं पठति। समीचीनम्। गतदिवसे एकवचनं बहुवचनम् इति अभ्यासं कृतवन्तः। पुनरपि किञ्चित् पश्यामः। सर्वेषाम् अभ्यासः भवतु एतदर्थम्। एकवारम् एतत् स्पष्टम् अभवत् यः कृतवान् आसम् अहम्। एतस्य उत्तराणि स्पष्टानि सन्ति सर्वेषाम्? आम् आचार्य। आम् महोदय। निर्देशः, निर्देशः इत्युक्ते सूचना, डायरेक्शन। किं कर्तव्यं किं न कर्तव्यम् इति सूचना, निर्देशः। पृच्छति क्रियापदस्य प्रयोगं कुर्मः। अत्र द्वितीया विभक्त्याः प्रयोगः अस्ति। वयं प्रथमस्तबके क्रियापदानि पठितवन्तः। स्मरन्ति सर्वे? आम् आचार्य। पृच्छति, पृच्छतः, पृच्छन्ति, सः पृच्छति।
तौ पृच्छतः ते पृच्छन्ति त्वं पृच्छसि युवां पृच्छथः यूयं पृच्छथ अहं पृच्छामि आवां पृच्छावः वयं पृच्छामः। पृच्छति प्रयोगः कुत्र भवति, पृच्छामि कुत्र भवति, पृच्छन्ति कुत्र भवति इति सम्यक् स्मरन्ति सर्वे? आचार्य। विस्मरणं तु नास्ति? न महोदय। अस्तु। छात्रः पृच्छति, छात्रः पृच्छन्ति अथवा छात्रः पृच्छामि, किं वाक्यं सत्यं? छात्रः पृच्छति। जनकः पृच्छामि, पृच्छथः, पृच्छतः, किं सत्यं? जनकः पृच्छति। ओ, जनकः पृच्छति इति सत्यं। पृच्छन्ति, पृच्छावः, पृच्छतः नास्ति सत्यं। अस्तु। पुत्री पृच्छन्ति, पृच्छामः, पृच्छामि, अत्र किं सत्यं? विकल्पः नास्ति, विकल्पात् बहिः वदन्ति। अस्तु, समीचीनं। पृच्छति इति विकल्पः सम्यक् अस्ति, एकवचनमस्ति प्रथमपुरुष। आवां पृच्छामि, पृच्छामः अथवा पृच्छावः, किं सम्यक्? आवां पृच्छावः। सर्वेषाम् उत्तरं समानमस्ति वा? नकल कुर्वन्ति सर्वे? अस्तु, समीचीनं। नहीं दिया तो ऑप्शन नहीं है तो क्या करने का फिर? ऑप्शन नहीं है तो बनाने का ऑप्शन। परीक्षायाम् ऑप्शन भवति एव, अहं केवलं भवतां दृढ़तार्थं ऑप्शन परिवर्तयामि। परीक्षा में आपको जो ऑप्शन होगा उसमें से एक सही ऑप्शन होगा, बाकी दो गलत होंगे। यहाँ पर केवल आपकी दृढ़ता कितनी है परखने के लिए ही मैंने किया। युवां पृच्छावः, पृच्छथः, पृच्छसि, पृच्छथ, किं सत्यं? अस्तु, तर्हि क्रियापदानां ज्ञानं सम्यक् अस्ति। भवतां सर्वेषां क्रियापदानां ज्ञानं सम्यक् अस्ति। अधुना केवलम् अत्र प्रकरणविषयं ज्ञानं। पृष्ठसङ्ख्या 58 अधिकं 100, अभ्यासः 82, पाठ्यबिन्दुः त्रिषु लिङ्गेषु द्वितीयायाः एकवचनस्य मिश्रिताः प्रयोगाः प्रच्छ धातुना सह, धातु प्रच्छ अस्ति, पृच्छति क्रियापदेन सह प्रयोगः अस्ति। सूचना मंजूषातः, अत्र मंजूषा अस्ति, पृच्छति, पृच्छतः, पृच्छन्ति इति मंजूषा अस्ति। मंजूषातः क्रियापदस्य, मंजूषातः क्रियापदस्य, कोष्ठतः कर्मपदस्य च, कोष्ठकमस्ति अध्यापकः, पुत्रः, प्राचार्यः, कोष्ठकः अस्ति। कोष्ठतः कर्मपदस्य च उचितं रूपं पूरयतः अथ उचितं रूपं पूरयन्तु। वाक्यमस्ति छात्रः, कोष्ठके शब्द अस्ति अध्यापकः, रिक्तस्थानमस्ति। मंजूषातः क्रियापदं स्वीकरोति, छात्रः पृच्छति, कोष्ठतः कर्मपदस्य उचितं रूपमस्ति अध्यापकं, छात्रः अध्यापकं पृच्छति। जनकः पुत्रः, जनकः पुत्रं पृच्छति, जनकः पुत्रं पृच्छति। अध्यापकः छात्रं पृच्छति, जनकः पुत्रं पृच्छति। जनकः कं पृच्छति? छात्रः अध्यापकं पृच्छति, छात्रः कं पृच्छति? छात्रः अध्यापकं पृच्छति।
कं पृच्छति अध्यापकं पृच्छति। हाँ, अस्तु, अहं प्रश्नं पृच्छामि, एकमेकं संख्यां वदामि, सर्वे वाक्यानि वदन्तु, नाम स्वीकरोमि, नामपूर्वकम् अत्र चैट् बाक्स् मध्ये नाम स्थापयन्तु स्वस्य। यः उत्तरं वक्तुम् इच्छति सः नाम लिखतु, अथवा अहं स्वेच्छया नाम स्वीकरोमि। संगीता, तृतीयं वाक्यम्। अध्यापकः प्राचार्यः। वैष्णवी महोदय। अध्यापकः प्राचार्यं पृच्छति। अनन्या महोदय, चतुर्थं वाक्यम्। पुत्री जननीं पृच्छति। पुत्री जननीं पृच्छति। जननी जननी। हाँ, पंचमं वाक्यम्। मारिया महोदय। आवां सखीं पृच्छावः। कोकिला महोदय, षष्ठं वाक्यं, बहु उत्तम उत्तरम्। युवां जनकं पृच्छतः। सुन्दरं, युवां जनकं पृच्छतः। धर्मेन्द्र महोदय। ते बालकाः सेवकं पृच्छन्ति। सुन्दरं, बहु उत्तमम्। अन्यः कः अस्ति? सिद्धि महोदय। वयं ते बालकाः सेवकं पृच्छन्ति। सुन्दरं। अग्रे अहं वदामि। कृतिका महोदय। वयं सचिवं पृच्छामः। सुन्दरं। बीना महोदय। अहं श्लोकं पृच्छामि। श्लोकं पृच्छामि। अहं श्लोकं पृच्छामि। सुन्दरम्। अग्रिम मीता वैष्णवी महोदय। ते कथां पृच्छन्ति। ते कथां पृच्छन्ति। पृच्छन्ति। हाँ। अग्रिमं वाक्यं। वैष्णवी महोदय, क्रमाङ्कः आगतः वा? आम् आचार्य। त्वं वार्तां पृच्छसि। त्वं वार्तां पृच्छसि। सुन्दरम्। यूयं मार्गं पृच्छथ। छात्रः अर्थं पृच्छति। सुन्दरं। जाई महोदय। बालिका उत्तरं पृच्छति। मति महोदय। आवां नियमं पृच्छावः। पुनः एकवारम्। आवां नियमं पृच्छावः। सुन्दरं। वैशाली महोदय। वयम् अध्यापिकां पृच्छामः। सुन्दरं। प्रवीणा महोदय। जनाः परिहारं पृच्छन्ति। जनाः पृच्छन्ति। सुन्दरं। नवदशं वाक्यं। हाँ, वदतु मीना महोदय। धनिकः सेवकं पृच्छति। सुन्दरम्। अग्रिमं वाक्यं कः वदति? कस्य आचार्य मैं बोलूं आचार्य? मीता महोदय। आपणिकः ग्राहकं पृच्छति। सुन्दरम्। आपणिकः ग्राहकं पृच्छति। पश्यन्तु, अत्र अभ्यासवाक्यानि सन्ति। 20 वाक्यानि पुस्तके लिखितवन्तः,
किन्तु वयं 20 वाक्यपर्यन्तं सीमिताः न भवामः। एतानि उदाहरणवाक्यानि सन्ति। व्यवहारकाले वयं भिन्नभिन्नवाक्यानां प्रयोगं कुर्मः। एतेषां वाक्यानां संस्कृतेन एवं प्रकारेण प्रयोगं कुर्मः। ये जो 20 वाक्य हमें यहाँ पर दिए हुए हैं, हमें इस 20 वाक्य को पूरा करके अपना दायित्व पूरा हुआ, अपना कर्तव्य पूरा हुआ, ऐसा नहीं सोचना है। इन 20 वाक्यों को आधार बना के हमें और वाक्य जो हम व्यवहार में बोलते हैं, हम व्यवहार करते हैं, उन व्यवहार वाक्यों को हमें इस तरह से प्रयोग करना है। हाँ, स्वेच्छया वाक्यानि कः वदति पृच्छति प्रयोगं कृत्वा कः कं कं पृच्छति। स्वेच्छया वाक्यानि वदन्ति वा पुस्तकात् बहिः? अध्यापकः प्रश्नं पृच्छति। सुन्दरम्। इतोपि वाक्यानि? स्वामिनी सेविकां पृच्छति। सुन्दरम्। इतोपि वाक्यानि? रुग्णः वैद्यं पृच्छति। सुन्दरम्। अध्यापकः छात्रं पृच्छति। सुन्दरम्। इतोपि? अम्बा बालकं पृच्छति। सुन्दरम्। इतोपि? जननी पुत्रीं पृच्छति। सुन्दरम्। इतोपि? अधिकारी सेवकं पृच्छति। इतोपि? सुन्दरम्। वार्ताहरः लोकप्रतिनिधिं पृच्छति। एकवारं वार्ताहरः लोकप्रतिनिधिं पृच्छति। सुन्दरं। जनप्रतिनिधिं लोकप्रतिनिधिं पृच्छति। निर्वाहकः प्रवासीं पृच्छति। सुन्दरम्। इतोपि? निर्वाहकः प्रवासीं पृच्छति। नटी सुन्दरम्। गुरुं पृच्छति। निर्वाहकः यात्रिकं पृच्छति। हाँ, निर्मला महोदय। पार्थः कृष्णं पृच्छति। ओह, सुन्दरं। पार्थः कृष्णं पृच्छति। हाँ, उत्तमम्। इतोपि वाक्यानि? अहं कं पृच्छामि, आवां कं पृच्छावः, वयम्, अहम् आवां वयं प्रयोगं कृत्वा। अहं वदामि आचार्य। अहं शिक्षकं पृच्छामि। सुन्दरं। सोनल जी। यूयं प्रश्नं पृच्छथ। सुन्दरं। यूयं प्रश्नं पृच्छथ। मयूरी महोदय। छात्रम् अर्थं पृच्छति। सुन्दरं। छात्रम् अर्थं पृच्छति। त्वं प्रश्नं पृच्छसि। हाँ, मयूरी महोदया अर्थं पृच्छति। इतोपि शब्दस्य कः अर्थः? अर्थं पृच्छति। अर्थः, अर्थम्। इतोपि इत्युक्ते और भी। हाँ, इतोपि कः पृच्छति? अहं मातां पृच्छामि। हाँ, अहम् अम्बां पृच्छामि। अहम् अनुजं पृच्छामि। सुन्दरम्। अहम् अनुजं पृच्छामि। इतोपि वाक्यानि? वयम् आचार्यं पृच्छामः। सुन्दरम्। इतोपि वाक्यानि? अहम् आवां वयं त्वं युवां यूयं। त्वं कं पृच्छसि? पृच्छामि। वयं किं पृच्छसि? समीचीनम्। पुनः पुनः एतत् वाक्यं पुनः। त्वं कं पृच्छसि? हाँ, त्वं कं पृच्छसि। सुन्दरम्। आरक्षकः चोरं पृच्छति। चोरं सही है? चोर को आरक्षकः चोरं पृच्छति। आरक्षकः चोरं पृच्छति। करेक्ट, सही है? सम्यक् अस्ति, सम्यक् अस्ति। आरक्षकः चोरं पृच्छति। वयं मन्त्रीं पृच्छामः। हाँ, मंत्री, सचिवः पर्यायवाची शब्द।
वयं सचिवं पृच्छामः। पृच्छामः। सुन्दरम्। पृच्छति एवमेव पश्यति क्रियापदं भिन्न भिन्न क्रियापदानाम् एवं प्रयोगः भवति। प्रयोगं कृत्वा वयं द्वितीया विभक्तिम् अवगन्तुं शक्नुमः। बालकः बालकं, छात्रः छात्रं, युवकः युवकं, सचिवः सचिवम्। एतत् परिवर्तनम् अस्ति। सचिवः स्थाने सचिवं वाक्ये वयं परिवर्तनं कुर्मः। एतस्य परिवर्तनस्य नाम अस्ति द्वितीया विभक्तिः। सचिवः प्रथमा विभक्तिः, सचिवं द्वितीया विभक्तिः। सर्वत्र सचिवः इति प्रयोगस्य शब्दस्य प्रयोगः न संभवति। बालकः सचिवः पृच्छति न, तर्हि किं वदामः? बालकः सचिवं पृच्छति। हाँ, तर्हि सचिवम् इति प्रयोगः अस्ति द्वितीया विभक्ति प्रयोगः। आशा करता हूँ द्वितीया विभक्ति विषये स्पष्टता अस्ति सर्वेषाम्। अस्ति खलु अधुना? आम् आचार्य। कुत्रापि क्लेशः नास्ति? नास्ति आचार्य। अस्तु, समीचीनम्। अग्रे चलामः। खादति नपुंसकलिङ्ग शब्दाः सन्ति अत्र। पृष्ठसङ्ख्या 49 अधिकं 100। अभ्यासः 83। द्वितीयायाः एकवचनस्य प्रयोगाः विविधैः धातुभिः सह। विविधानि क्रियापदानि सन्ति। खादति, पठति, लिखति, पश्यति। किन्तु वाक्यानि द्वितीया विभक्त्याः। उदाहरणानुसारं वाक्यानि लिखन्तु। प्रथमं पदमस्ति बालकः। अत्र एकं पदमस्ति बालकः। वयं परिवर्तयितुं शक्नुमः। अनन्तरं बालकः प्रथमं वाक्यम्, अनन्तरं शब्द अस्ति फल, पुस्तक, दुग्ध, दूरदर्शन, नपुंसकलिङ्ग शब्दाः सन्ति। एतेषां शब्दानां द्वितीया विभक्तिपदम् आवश्यकम्। अनन्तरं क्रियापदं बालकः खादति। बालकः खादति। बालकः किं करोति? बालकः खादति। हाँ, बालकः पठति। बालकः किं करोति? बालकः पुस्तकं पठति। बालकः लिखति। बालकः किं करोति? हाँ, अधुना अहं वदामि तावत् वदन्तु। जितना मैं बुलवा रहा हूँ उतना ही बोलिए। हाँ, बालकः पिबति। बालकः किं करोति? पिबति। हाँ, बालकः पश्यति। बालकः किं करोति? बालकः पश्यति। मैं जितना बोल रहा हूँ उतना ही बोलना है, आपको भी ऐड नहीं करना, जोड़ना नहीं है बात। अनन्तरम अभ्यासं कारयेम। हाँ, बालकः खादति। बालकः किं करोति? बालकः खादति। हाँ, अग्रिमः प्रश्नः अस्ति बालकः फल। बालकः फलं खादति। बालकः फल खादति न। बालकः फल खादति न। बालकः फलं खादति। बालकः फलं खादति। बालकः किं खादति? बालकः फलं खादति। बालकः किं खादति? बालकः फलं खादति। बालकः पठति। बालकः पुस्तक पठति। बालकः पुस्तकं पठति। बालकः पुस्तकं पठति। बालकः किं पठति?
बालकः किं पठति? पठते इति। बालकः पत्र लिखति। बालकः पत्रं लिखति। बालकः पत्रं लिखति। बालकः किं लिखति? बालकः किं खादति? बालकः फलं खादति। बालकः किं पठति? बालकः किं लिखति? सुन्दरं। परिवर्तनम् अवगच्छन्ति। फल फलं, पुस्तक पुस्तकं, पत्र पत्रं, दुग्ध दूरदर्शन पुष्प पुस्तक मोदक क्रीडनक गीत गीतम्। अस्तु, तर्हि एतानि वाक्यानि सन्ति। एकम् एकं वाक्यम् अहं पृच्छामि, भवन्तः वदन्तु। साई महोदय, चतुर्थं वाक्यं वदतु। सरोज महोदय, चतुर्थं वाक्यं वदतु। हाँ, साई महोदय, स्वागत। स्क्रीन नहीं दिख रही है सर, और मेरे पास अभी पुस्तक नहीं है। अस्तु। हाँ हाँ दिख रही है। बालकः दुग्धं पिबति। हाँ, प्रश्नः कथं भवति? बालकः किं पिबति? हाँ, प्रश्नरूपेण पृच्छतु, वाक्यरूपेण न, प्रश्नरूपेण। बालकः किं पिबति? बालकः दुग्धं पिबति। सुंदरम। पंचमं वाक्यं सरोज मंगल, सरोज महोदय। सर मैं बाहर पे हूँ, इसके लिए बोल नहीं रही हूँ। अस्तु अस्तु, बहिर्वक्तुम् अनुमतिः नास्ति वा? अस्तु, सोनल दीक्षित, सोनल महोदय। हाँ मैडम। कौन सा वाक्यं? फिर पंचमं वाक्यं। बालकः किं पश्यति? बालकः दूरदर्शनं पश्यति। दूरदर्शनं पश्यति। पुनः एकवारं। दूरदर्शनं। हाँ, बालकः किं पश्यति? बालकः दूरदर्शनं पश्यति। सुन्दरं। बालकः दूरदर्शनं पश्यति। सुमति महोदय। बालकः पुष्पं जिघ्रति। प्रश्नः? बालकः किं करोति? किं जिघ्रति? किं जिघ्रति। प्रश्नः? बालकः किं जिघ्रति? बालकः पुष्पं जिघ्रति। सुंदरम। जिघ्रति, जिघ्रति इत्युक्ते किं? कः अर्थः जिघ्रति? एकः वदतु, कोऽपि कः वदति? एकः। सुमति महोदय वदति वा? जिघ्रति जाई महोदय कः वदति? अन्यः कोऽपि? जिघ्रति इत्युक्ते किम्? आचार्य सुङ्घ्ना, सुगन्ध लेना, सुङ्घ्ना। अस्तु, सम्यक्। नयति, नयति इत्युक्ते किं? कः वदति? अनन्या महोदय, नयति इत्युक्ते किं? घेऊन जाने, उधर इधर से उधर तक लेके जाना। लेकर जाना, हाँ, ले जाता है, नयति। सुंदरम। यच्छति,
कः वदति यच्छति? निर्मला महोदया वदति। यच्छति मतलब ददाति का है रूप आचार्य। हाँ, यच्छति देना। यच्छति अर्थात ददाति, देता है। समीचीनं। षष्ठं वाक्यं वदति वा निर्मला महोदया? सप्तमं वाक्यं। वदामि वा? आं वदतु। आचार्य मेरा माइक बंद था। आचार्य क्षम्यताम। बालक, चलिए क्षमा कर दिया। बालक पुष्पम, बाद में क्या है स्क्रीन में दिखता नहीं। बालक पुष्पम, सप्तमं वाक्यम। बालक पुस्तकम, पर आगे नहीं दिखता क्रियापद। जिग्रति आचार्य, जिग्रति है। नयति। नयति, बालक पुष्पम नयति। पुस्तकम, बालकः पुस्तकं नयति। अष्टमं वाक्यं कः वदति? मयूरी महोदया भवती वदति वा? आचार्य। वदतु अष्टमं वाक्यं। बालकः मोदकं यच्छति। सुन्दरं। प्रश्नवाक्यं? बालकः किं यच्छति? हाँ, बालकः किं यच्छति? उत्तरं बालकः किं यच्छति? बालकः मोदकं यच्छति। हाँ, वयम किम कुर्मः? हम प्रश्न जब पूछते तो उसको भी वाक्य के रूप में बोलते हैं। प्रश्न को प्रश्न के रूप में बालकः किम यच्छति, ये वाक्य हो गया। बालकः किम यच्छति, थोड़ा सा बोलने का तरीका, टोन थोड़ा चेंज करना। अस्तु आचार्य। समीचीन। तो यहाँ पर जो दूसरा ग्रुप है, दूसरा ग्रुप ना बालक के बाद वाला जो फलम, पुष्पम, पुस्तकम, ये जो ग्रुप है पूरा नपुंसकलिंग शब्दों का है। यहाँ प्रथमा विभक्ति में भी फलम बनता है, द्वितीय विभक्ति में भी फलम ही बनता है, परिवर्तन नहीं है एक वचन में। पुष्पम पुष्पम, चित्रम चित्रम, वस्त्रम वस्त्रम, ये जितने भी नपुंसकलिंग शब्द है यहाँ कुछ उदाहरण रूपेण सन्ति, उदाहरण के रूप में, किंतु सर्वेषां शब्दानां समानं व्यवहारः भवति। हाँ, हर्ष भवान् वदति वा नवमं वाक्यं? नवमम् अस्ति दशमं? हाँ, नवमं। हर्ष। अस्तु, कृतिका महोदया भवती वदति वा नवमं वाक्यं? अहं वदामि वा? सर अहं वदामि। द्वारम्। अहं वदामि वा? हाँ, वदतु वदतु। आम्। बालकः किं क्रीडनक? सर मेरा ऑडियो बंद था, मैं बोलती हूँ बालकः किं गायति? बालकः गीतं गायति। सुंदर। बालकः गीतं गायति। इतोपि वाक्यानि वयं वक्तुं शक्नुमः। पश्यन्तु, पठति, खादति, लिखति, पिबति, जिघ्रति, यच्छति, उदाहरणरूपेण क्रियापदानि सन्ति। किन्तु बालकः इति शब्दस्य अत्र परिवर्तनं नास्ति। बालकं फलं खादति एवम् अस्ति वा? बालकः शब्द अस्ति अत्र प्रथमा विभक्ति। बालकः शब्द अत्र का विभक्तिः? प्रथमा विभक्ति। प्रथमा। हाँ, फलं, पुस्तकं, पत्रं, दुग्धम्, अत्र द्वितीया विभक्तिः। फलं, पुष्पं, पुस्तकं, दूरदर्शनम्, अत्र का विभक्तिः? द्वितीया विभक्ति। खादति, पठति, लिखति इति क्रियापदम्। किं किं क्रियापदम् अस्ति? खादति, वदति, गच्छति।
उत्तमं, पर्याप्तं। तर्हि एतत् स्पष्टमस्ति खलु? बालकः फलं खादति इति वाक्यं शुद्धमस्ति। बालकः फलं, बालक फल को खाता है, किन्तु यदि वयं दोषकारणेन फलं बालकं खादति इति लिखामः, कः अर्थः भवति? फल बालक को खाता है। हाँ, आप क्रम चेंज मत कीजिए। बालकम फलम खादति, गलती से कर दिया, सर ने बोला है द्वितीया विभक्ति करनी है, बालकः बालकम। द्वितीया विभक्ति तो किया, लेकिन कहाँ करनी वो नहीं समझा, तो फलम को वैसा ही रखा। फलम तो पहले से ही म है, तो बालकः कोई जबरदस्ती चलो बदल देते हैं। बालकम फलम खादति, आपने शब्द का ऑर्डर चेंज नहीं किया, क्रम चेंज नहीं किया, लेकिन विभक्तिम परिवर्तितवन्तः, तदापि अर्थ परिवर्तितः भवति, अर्थ बदल जाएगा। बालक को फल खाता है, एतत् वाक्यं शुद्धं वा? न। अतः अवधानम आवश्यकम, ध्यानम आवश्यकम। परिवर्तनं करोमि किन्तु कुत्र करोमि इति निश्चयः भवतु। बालकः फलं खादति, शुद्धं वाक्यं। बालकः दुग्धं पिबति, शुद्धं वाक्यं। छात्रः पुष्पं जिघ्रति, पुत्रः मोदकं यच्छति, शुद्धं वाक्यं। तर्हि शुद्धम अशुद्धम इति व्यवहार रूपेण पश्यामः, व्यवहारिक रूप से इसको देखना है। अत्र पर्यन्तं कस्य अपि क्लेशः अस्ति वा, कष्टम् अस्ति वा? न। सम्यक् अस्ति। अत्र मारिया महोदय एकं प्रश्नं लिखितवती अस्ति, अहं सामान्यम् एकनिमेषे उत्तरं वदामि। हलन्त शब्द और अनुस्वार कहाँ पर लिखना है? मोदकः शब्द अस्ति, कुत्र मोदकम् इति लिखामः, कुत्र अनुस्वारं लिखामः, मोदकम् इति प्रश्नः प्रायः सर्वेषां प्रश्नः भवति। ये प्रश्न आप सबके मन में भी होगा कहीं न कहीं कि कहाँ लिखे ऐसा। तो मोदकम् इति शब्द अस्ति, तस्मात् अनन्तरम् आगामी शब्द अस्ति इति दृष्ट्वा वयं ध्यानं कुर्मः। मोदकम ये शब्द अंतिम है, एतस्मात् पश्चात् किमपि नास्ति। वाक्यं समाप्तम् अस्ति, मोदकम किमपि नास्ति, पूर्णविरामः अस्ति, तर्हि मोदकम म हलन्त इति लिखामः। हेलो सर, आपने मुझे नहीं अभी कुछ नहीं, अभी रुकिए हर्ष, बीच में नहीं बोलते। हाँ, मोदकम शब्द अस्ति, अनन्तरम् अ आ इ इति शब्दाः सन्ति। अ आ किसी भी स्वर से शुरू होने वाला शब्द हो, स्वर से शुरू होने वाला कोई भी शब्द आता है, पहला अक्षर स्वर है, तर्हि वयं म इति हलन्तं लिखामः। मोदकम एकं वाक्यम् अहं लिखामि, मोदकम अस्ति, आ मोदकम आसीत्, एवं तर्हि मोदकम म हलन्त लिखामः वयम्। अवगच्छन्ति? किन्तु मोदकम अनन्तरं स्वरव्यञ्जनः नास्ति, स्वरवर्णः नास्ति, व्यञ्जनवर्णः अस्ति। खादति, स्थापयति, स्वीकरोति, प्रथम अक्षरं व्यञ्जनम् अस्ति, तर्हि मोदकम् इति अनुस्वारः भवति। ऐसे कोई भी शब्द लेंगे, अहम, त्वम, आवाम, युवाम, प्रत्येकं शब्दस्य कृते सामान्यः नियमः अस्ति। कः नियमः? क्या नियम है कि यदि वहां पर उस म के बाद में कोई भी पहला अक्षर स्वरः अस्ति, स्वरवर्णः अस्ति, तभी म इति लिखामः। उस वाक्य का अंतिम अक्षर म आता है, उस म के बाद में कोई भी शब्द नहीं है, कोई भी अक्षर नहीं है, केवल पूर्ण विराम है, तो भी म पूरा लिखेंगे। तो म को अनुस्वार रूपेण परिवर्तनं कुत्र कुर्मः? यदा व्यञ्जनम्।
प्रथमम् अक्षरं व्यञ्जनम् अस्ति। खादति, पिबति, करोति, स्थापयति। भोजनं करोति, किं लिखन्ति? म लिखन्ति अथवा अनुस्वारम्? अनुस्वारम्। हाँ, फलं फलरसं पिबति, किं लिखति? अनुस्वार अथवा म? अनुस्वारम्। हाँ, वृक्षम् आरोहति, किं लिखति? म। हलन्त मकारं लिखामः। सम्यक्। मञ्जूषा इति शब्दः अस्ति। मञ्जूषा इत्युक्ते बॉक्स, पेटी। अत्र कोष्ठक अस्ति। पूरा जो कोष्ठक मतलब ब्रैकेट। ब्रैकेट में दिए हुए शब्द को द्वितीया विभक्ति में बदलना है, और मंजूषा में जो दी हुई पठति, पठतः, पठन्ति, पेटी या बॉक्स में जो दिया हुआ शब्द है उसको ये उचित क्रियापद को वहां से लेकर के वाक्य में रखना है। अग्रे चलामः। सर्वं स्पष्टम् इति अनुमानं करोमि। अकारान्त पुल्लिंग शब्दाः सन्ति, तेषाम् एकवचनं वयं पठितवन्तः। अधुना द्विवचनं बहुवचनं पठामः। अहं पठामि, अहं पठामि, आवां पठावः, वयं पठामः, वयं पठामः। वयं किं किं पठामः? अत्र वाक्यद्वारा अभ्यासं कुर्मः। वयं समाचारः, वयं ग्रन्थः, वयं निबन्धः, वयं पाठः, वयं मन्त्रः। एवमेव अत्र शब्दाः सन्ति। वयं पाठं पठामः, पाठः परिवर्तनं, पाठं। वयं पाठं पठामः। मन्त्रः, वयं मन्त्रः पठामः। शुद्धं वाक्यं वा? न। किं वाक्यं शुद्धं? हाँ, पाठः पाठं, मन्त्रः मन्त्रम्। हाँ, मन्त्रः इति स्थाने मन्त्रम् इति लिखन्ति। एतत् एव द्वितीया विभक्ति रूपम्। इसी को द्वितीया विभक्ति का रूप बोलते हैं, मंत्रम। वयं समाचारः पठामः। शुद्धं वाक्यं? वयं समाचारं पठामः। वयं अध्यायः पठामः। वयम् अध्यायं पठामः। समीचीनम्। अध्यायः इति जानन्ति खलु सर्वे? गीता पुस्तके प्रथमः अध्यायः, द्वितीयः अध्यायः, समीचीनं, पंचमः अध्यायः, चैप्टर। अध्यायः, अध्यायम्। समीचीनम्। अस्तु, एकः पाठः अस्ति तर्हि अहं पाठं पठामि अथवा वयं पाठं पठामः। किन्तु एकः पाठः अस्ति, इतोपि एकः पाठः अस्ति, इत्युक्ते द्वौ पाठौ स्तः। तर्हि किं वाक्यं भवति? वयं पाठौ पठामः। वयं पाठौ पठामः। वयं मन्त्रः वयं मन्त्रौ पठामः। वयं पाठौ पठामः। वयं कौ पठामः? वयं पाठौ वयं मन्त्रौ पठामः। वयं कौ पठामः? वयं मन्त्रौ सुन्दरं। वयं पठामः। अत्र प्रश्नः अपि वयं पठामः, वयं कौ पठामः। किन्तु यदि मध्यमपुरुषेण पृष्टवां यूयं कौ पठथ? उत्तरं वयं मन्त्रौ पठामः। यूयं समाचारौ, यूयं कौ पठथ? यूयं वयं प्रश्नः यूयं, तुम क्या पढ़ते हो? तो हम उत्तर क्या देते हैं? तुम पुस्तक पढ़ते हो, ऐसा देते हैं। अहं समाचारौ पठामः।
अहम समाचारौ पठामः। वयं अभिनंदन। समाचारौ पठामः। यूयम आएगा, यूयम है तो वयम आएगा। वयं समाचारौ पठामः। यूयं कौ पठथ अध्यायौ। वयम् वयम अध्यायौ अध्यायौ पठामः। हाँ, थोड़ी सी अभी गड़बड़ हुई चारों उत्तर में। अभी भी गाड़ी पटरी पर नहीं आई जैसी आनी चाहिए। पुनः एक बारम अहम प्रश्नं पृच्छामि, एकम एकम नाम स्वीकरोमि। हाँ? पुस्तकम् अस्ति उद्घाटयन्तु। अहम स्क्रीन किंचित पार्श्वे करोमि। पाठौ इति विकल्पः अस्ति। अहम नाम स्वीकरोमि। निर्मला महोदया, पाठौ यूयं कौ पठथ। वयम पाठौ पठामः। सुंदरम। सर्वेषां श्रवणं भवति, स्पष्टमस्ति उत्तरम्? हाँ, पुनः एकवारं पृच्छामि। निर्मला महोदय उत्तरं वदतु। यूयं कौ पठथ। वयम पाठौ पठामः। सुंदरम, बहु उत्तम। वैष्णवी महोदय मंत्रौ यूयं कौ पठथ। वयं मन्त्रौ पठामः। सुंदरम, बहु उत्तमम्। कोकिला महोदय समाचारौ यूयं कौ पठथ। यूयं समाचारौ पठामः। वयं समाचारौ पठामः। पुनः एक बार, यूयं कौ पठथ। वयं समाचारौ पठामः। सुंदरम, बहुत। कृतिका महोदय अध्यायौ यूयं कौ पठथ। वयम् अध्यायौ पठामः। सुंदरम। संजय महोदय निबंधौ यूयं कौ पठथ। अस्ति वा संजय महोदय? कृपया। वयम् अध्यायौ पठामः। हाँ, निबंधौ विकल्प अस्ति। निबंधौ यूयं कौ पठथ। वयं निबंधौ पठामः। धर्मेंद्र महोदय लेखौ यूयं कौ पठथ। वयं लेखौ पठामः। पुनः एक बारं। वयं लेखौ पठामः। सुंदरम, बहु उत्तम। हाँ, अग्रे अस्ति लेखिता महोदय श्लोकौ यूयं कौ पठथ। वयं यूयं कौ पठथ। उत्तरम् वयं श्लोकौ पठामः। सुंदरम। मनीषा मिस्त्री महोदय शब्दौ यूयं कौ पठथ। वयं श्लोकौ पठामः। वयं शब्दौ पठामः। सुंदरम। शब्दः द्विवचने शब्दौ, श्लोकः द्विवचने श्लोकौ। प्रश्नः कौ पठत यूयं कौ पठथ। आवां श्लोकौ पठामः। आवां पठावः। आवां श्लोकौ पठावः। वयं श्लोकौ पठामः। अग्रे अस्ति बहुवचन पाठाः। वयं प्रथमं पाठं पठामः। वयं द्वितीयं पाठं पठामः। वयं तृतीयं पाठं पठामः। चतुर्थं पाठम् अपि पठामः। वयं पाठाः। वयं पाठान् पठामः। 5 पाठान्, 10 पाठान्, 3 पाठान्, 7 पाठान्। वयं बहु अधिकान् पाठान् पठामः। मंत्राः। वयं मंत्रान् पठामः। समाचाराः। वयं समाचारान् पठामः। हाँ, श्रीमान शिरीष महोदय पाठाः विकल्प अस्ति। पाठाः यूयं कान् पठथ। शब्द क्या है आचार्य जी? पाठान। पाठान। वयम पाठान। वयम पाठान पठामः। हाँ,
वयम पाठम पठामह, मतलब है हम सब एक पाठ को पढ़ते हैं। पाठम, वयम पाठौ पठामह, इसका मतलब है हम सब मिलकर के 2 पाठ पढ़ते हैं। और वयम पाठान पठामह इत्युक्ते हम सब बहुत सारे पाठों को पढ़ते हैं। 3, 4, 5 पाठों की संख्या ज्यादा हो सकती है, बहुत सारे पाठों को पढ़ते हैं। नेहा जोशी महोदया, मंत्राः विकल्पः अस्ति मंत्राः। यूयं कान् पठथ? वयं मंत्रान् पठामः। वयं मंत्रान् पठामः। सुंदर। पूर्वा महोदया, यूयं कान् पठथ? समाचाराः। वयं समाचारं पठामः। समाचाराः। समाचारां समाचारान् समाचारान् पठामः। समीचीनम्। हर्ष, अध्यायाः विकल्पः अस्ति अध्यायाः। यूयं कान् पठथ? यूयम् अध्यायान् पठत। पुनः एकवारं विचिन्त्य वदतु। यूयं कान् पठथ? यूयम् अध्यायान् पठत। हाँ, इसका क्या अर्थ होगा इस वाक्य का? यूयम अध्यायान पठत, इसका क्या अर्थ होगा? आप अध्यायन का नहीं पता, आप अध्याय पढ़ते हो। हाँ, आप सब अध्यायों को पढ़ते हो। तो ये प्रश्न मैंने पूछा था, आप सब क्या पढ़ते हो? तो उत्तर क्या बोलते हैं? वयम अध्यायान् पठामः। सुंदरम। वयम अध्यायान् पठामः। अधुना किंचित वयम अभ्यासं कुर्मः। अहं वदामि पाठः, भवन्तः किं वदिष्यन्ति? पाठान्। पाठान्। किं वदन्ति? पाठम। पाठान्। पाठम अथवा पाठान्? पाठम्। पाठम। पाठः। मंत्रः। श्लोकः। समाचारः। समाचारम्। समाचारः। निबन्धः। अध्यायः। अध्यायम्। श्लोकः। लेखः। एकवचनम् अस्ति तर्हि परिवर्तनम् अपि एकवचने। विभक्ति बदली है, शब्द यदि पाठः दिया है तो आपको पाठम एकवचने एव परिवर्तनं कुर्वन्तु। स्पष्टं? हाँ, अधुना प्रश्न क्या होगा पहले इसमें? पाठम मंत्रम परिवर्तनं करोतु, द्वितीया विभक्ति परिवर्तनं करोतु। पाठः अस्ति तर्हि पाठम् इत्येव कुर्मः। अस्तु, द्विवचने पश्यामः। पाठौ मंत्रौ। पाठौ परिवर्तनं कुर्वन्तु, द्वितीया विभक्ति। पाठौ। मंत्रौ। समाचारौ। शब्दौ। ग्रंथौ। लेखौ। अध्यायौ। हाँ, लेखन समये द्विवचने किमपि परिवर्तनं नास्ति। विभक्ति बदल रही, उसका नाम बदल जाएगा, लेकिन लिखने में कोई फर्क नहीं आएगा। अध्यायौ दिया है तो आपको अध्यायम नहीं करना है, अध्यायान नहीं करना। अध्यायौ दिया है वैसा का वैसा लिख दीजिए, जैसा है वैसा। स्पष्टम सर्वेषाम्? आम। बहुवचने
सावधानतया उत्तरं वदतु। पाठाः द्वितीया विभक्ति मध्ये पाठाः शब्दाः श्लोकान् समाचाराः लेखाः अध्यायाः छात्राः शिक्षकाः भारतीयाः स्पष्टं सर्वेषां समीचीनं। पश्यतु अधुना अत्र एते प्रश्नाः सन्ति 160 पृष्ठ उपरि यदस्ति ते प्रश्नाः सन्ति तेषाम् उत्तराणि कुत्र लिखन्ति अत्र 61 अधिकं 100 161 पृष्ठ उपरि लिखन्तु 84 अभ्यासः अस्ति अत्र वयं पाठं पठामः वयं मन्त्रं पठामः वयं समाचारं पठामः वयं अध्यायं पठामः। एतानि 4 वाक्यानि सन्ति। कति वाक्यानि सन्ति? क्वेश्चन कैसे आएगा? वयम पाठम पठामः, इसका क्वेश्चन कैसे बनेगा सर? यूयम किम पठामः, यूयम कम पठथ। ओके, पहले पूछा था ना आपने। हाँ, वयं पाठं पठामः वयं मन्त्रं पठामः वयं समाचारं पठामः वयं अध्यायं पठामः। अत्र पाठं मन्त्रं समाचारम् और अध्यायं 4 शब्दाः सन्ति। तर्हि अत्र यदा पठामः इति क्रियापदम् अस्ति तर्हि अनुस्वारं लिखन्ति अथवा म लिखन्ति? किं लिखिष्यन्ति? अनुस्वारं लिखन्ति। सम्यक् खलु? हाँ, एतानि 4 वाक्यानि सन्ति। एतेषां 4 वाक्यानाम् एकमपि वाक्यं भवति। इन 4 छोटे छोटे वाक्यों का एकम महावाक्यं भवति। एक बड़ा वाक्य बन सकता है। भवति तत् वाक्यं एवं पाठं मंत्रं समाचारम् अध्यायं च। ऊपर ही पश्यन्तु, ऊपर देखिए, इस वाक्य 4 वाक्यों के ऊपर वो वाक्य दिया हुआ है। वयं पाठं मंत्रं समाचारम् अध्यायं च पठामः। इसमें अल्प विराम नहीं आएगा? अल्प विराम न, संस्कृत भाषायाम् अल्प विरामः नास्ति। अत्र अल्प विरामः न भवति। च इति अन्ते आगच्छति। पाठं मंत्रम समाचारम। तो पाठम और मंत्रम में अनुस्वार किया है क्योंकि पीछे जो अक्षर आ रहा है वो व्यंजनम अस्ति। तो समाचारम अनन्तरम अध्याय शब्द अस्ति स्वरः, अतः समाचारम म लिखितवन्तः। स्पष्टम् अस्ति एतत्? और अध्यायम हिंदी में बोलेंगे तो समाचार और अध्याय, इंग्लिश में भी बोलेंगे तो समाचार एंड अध्याय। किंतु संस्कृत भाषायां च एक शब्द और पीछे, समाचारम अध्यायम च पठामः। समीचीनम्। द्वितीयम् अस्ति द्विवचनस्य। वयं पाठौ मंत्रौ अध्यायौ च पठामः। एकं महावाक्यम् अस्ति। एतस्य 4 वाक्यानि कुर्मः। प्रथमं वाक्यं किं भवति? वयं पठामः। द्वितीयं वाक्यं वयं पठामः। तृतीयं वाक्यं वयं समाचारं पठामः। चतुर्थं वाक्यं वयं सुंदर, वयं अध्यायौ पठामः। एवं एव बहुवचने अपि वाक्यानि सन्ति। एकं महावाक्यम् अस्ति, वयं पाठान् मंत्रान्
समाचारान् अध्यायान् पठामः। विस्तृतं वाक्यमस्ति तस्य लघु लघु वाक्यानि चत्वारि। प्रथमं वाक्यं वयं पाठान् पठामः। द्वितीयं वाक्यं वयं पठामः। तृतीयं वयं समाचारान् पठामः। चतुर्थं अध्यायान् पठामः। सुन्दरं, समीचीनं। तर्हि अत्र प्रथमा विभक्तिः द्वितीया विभक्तिः इति भेदः स्पष्टः। सम्यक् खलु? अधुना किञ्चित् अभ्यासं कुर्मः। रूप अभ्यासः। पाठः प्रथमा विभक्तिः रूपं, पाठं द्वितीया विभक्ति रूपं। अहम् एकवचनं वदामि, प्रथमा विभक्ति एकवचनं वदामि, पाठः। भवन्तः किं वदन्ति? पाठं पाठौ। सुन्दरं। तर्हि पृष्ठसङ्ख्या 62, 62 अधिकं 100, अभ्यासः 85। पाठ्यबिन्दुः अकारान्त पुल्लिङ्ग शब्दानां द्वितीया रूपाणि, अकारान्त पुल्लिङ्ग शब्दानां द्वितीया विभक्ति रूपाणि। सूचना उदाहरणानुसारम् अकारान्त पुल्लिङ्ग शब्दानां द्वितीया विभक्ति द्वितीयान्त रूपाणि लिखन्तु। उदाहरण रूपेण अहं वदामि, पाठः पाठं, पाठौ पाठान्, ग्रन्थः ग्रन्थं ग्रन्थो ग्रन्थान्। सुन्दरं। तर्हि एकम् एकम् अहं पृच्छामि। अहं सर्वे मैक् म्यूट् कुर्वन्तु। अहं नाम वदामि अथवा भवन्तः नाम लिखन्तु। अत्र भवन्तः नाम चैट् बाक्स् मध्ये लिखन्तु। अहम् अवसरं ददामि वक्तुं। कः कः वक्तुम् इच्छति? गीता महोदया वदतु। द्वितीय शब्द अस्ति संवादः। संवादं, संवादौ, संवादान्। सुन्दरम्। अग्रिमं वाक्यं रश्मि महोदया। विद्यालयः। विद्यालयं, विद्यालयौ, विद्यालयान्। सुन्दरं। कृतिका महोदया। मासः। मासं, मासौ, मासान्। मासः इत्युक्ते मंथ, जनवरी फरवरी अथवा कार्तिक मार्गशीर्ष। समीचीनं। नेहा महोदया उक्तवती वा भवती? जी। अस्तु। वैष्णवी महोदया। सप्ताह। सप्ताहं, सप्ताहौ, सप्ताहान्। सुन्दरम्। अग्रे अस्ति सिद्धि महोदया। दिवसं, दिवसो, दिवसान्। मीना रावल महोदया। नास्ति वा? रश्मि महोदया। आचार्य स्पीकर बंद था मेरा। अस्तु। पक्षं, पक्षौ, पक्षान्। पक्षः इत्युक्ते किं जानन्ति वा? 15 दिन का होता है। 15 days। शुक्ल पक्ष। हाँ, सप्ताहः इत्युक्ते 7 दिनानां समूहः। पक्षः इत्युक्ते कृष्ण पक्ष, शुक्ल पक्ष। शुक्ल पक्ष। समीचीनं। शुक्लपक्षः, कृष्णपक्षः। मीता महोदया। आमाचार्य। दिनाङ्कं, दिनाङ्कौ, दिनाङ्कान्। सुन्दरं। जाई पंडित महोदया। शशकं, शशकौ, शशकान्। सुन्दरं, बहु उत्तमम्। हर्ष। सर मुझे स्क्रीन शेयर करेंगे? आम। सर वापिस शब्द बोलिए। शशकः। शशकं, शशकौ, शशकान्। सुन्दरं, बहु उत्तमम्। मंजुला महोदया उक्तवती वा भवती?
जी आचार्य जी। सिद्धि महोदया उक्तवती जी। मारिया शुकम हाँ वदतु। शुकम शुकौ शुकान्। सुन्दरं। मारिया महोदया। एकादश मृगः। अनन्या महोदया। मृगम मृगौ मृगान। सुन्दरं। सर मैं अभी बोलती हूँ दूसरा। हाँ वदतु। शुकः शुकम शुको शुकान। सुन्दरं। विद्या वजे विद्या महोदया। पिकः। पिकम पिकौ पिकान। सौम्या महोदया। खगः। बकम बकौ बकान। सुन्दरं। बकं बकौ बकान्। शिरीष महोदय। आपणः। साई आपणः। गीता महोदया। आपणः। आपणम् आपणौ आपणान्। सुन्दर। शकटः कः वदति? अहं वदामि आचार्य। आं वदतु। आशावरी महोदय। शकटः। शकटः शकटं शकटौ शकटान्। श्रीमान धर्मेंद्र महोदय। चंद्रः। आम् आचार्य। चंद्रम चंद्रो चंद्रान। कोकिला महोदया। आपणिकः। आपणिकम् आपणिकौ आपणिकान्। सुंदर। कोकिला महोदया प्रथमा विभक्तिम अपि वदतु द्वितीया विभक्तिम अपि वदतु। चंद्रः चंद्रौ चंद्राः चंद्रम चंद्रौ चंद्रान्। प्रथमा विभक्ति द्वितीया विभक्ति उभयमपि। आपणिकः आपणिकौ आपणिकान् आपणिकम् आपणिकौ आपणिकान्। सुंदर। नेहा जोशी महोदया। सूर्य शब्द प्रथमा विभक्तिमपि द्वितीया विभक्तिमपि वक्तुं शक्नोति? कृपया। सूर्यः सूर्यौ सूर्याः सूर्यं सूर्यौ सूर्यान्। सुंदर। संजय महोदय। वैद्यं वैद्यौ वैद्यान्। हाँ प्रथमा विभक्तिमपि वदति वा? वैद्यः वैद्यः वैद्यो वैद्यः। हाँ वैद्यः वैद्यौ वैद्याः। वैद्यं वैद्यौ वैद्यान्। सम्यक्। अत्र पर्यन्तं वयं पुल्लिङ्ग शब्दानाम् अभ्यासं कृतवन्तः। अग्रे अस्ति मुख्यं जो परिवर्तनम् अस्ति तत् प्रथमा विभक्ति एकवचने द्वितीया एकवचने प्रथमा बहुवचने द्वितीया बहुवचने द्विवचने समानम् अस्ति अतः अवधानम् आवश्यकं द्वितीया विभक्ति एकवचने बहुवचने च। एतदर्थम् अभ्यासः अस्ति। अभ्यासः षडशीतिः पृष्ठसंख्या 63 अधिकम् 100। पाठ्यबिन्दुः अकारान्त पुल्लिंग शब्दानाम् अपु। अपु इत्युक्ते किम्? अकारान्त पुल्लिंग। अकारान्त पुल्लिंग शब्दानां द्वितीया एक डॉट बहु डॉट एक इत्युक्ते एकवचनम्। एकवचनं बहुवचनं। तर्हि ग्रन्थः एकवचने ग्रन्थम् वचने ग्रन्थान्। ग्रन्थम् और ग्रन्थान् कस्यां विभक्त्यां का विभक्ति अस्ति? द्वितीय द्वितीया विभक्ति। और ग्रन्थः ग्रन्थाः का विभक्ति?
प्रथमा विभक्ति। अस्तु। शब्दः शब्दाः का विभक्तिः? प्रथमा विभक्ति। शब्दं शब्दान् का विभक्तिः? लेखः लेखाः का विभक्तिः? प्रथमा विभक्ति। लेखं लेखान् का विभक्तिः? समाचारं समाचारान् का विभक्तिः? समाचारः समाचाराः का विभक्तिः? स्पष्टता अस्ति खलु? तर्हि अत्र केवलम् एकवचनं ददामि। प्रथमा विभक्ति एकवचनं। मन्त्रः श्लोकः भवन्तः उपरि एकवचनं लिखतु, द्वितीया विभक्त्याः अधः बहुवचनं लिखतु। मन्त्रः। अनिता महोदय उत्तरं वदतु। मन्त्रः। मंत्रान्। एकवचनं बहुवचनं? मंत्र मंत्रं मंत्रान्। सुन्दरं। मन्त्रं मन्त्रान्। प्रवीण अग्रिमम् उत्तरं वद। श्लोकं श्लोकान्। हाँ, प्रवीणा महोदय पुनः वदतु। श्लोकं। श्लोकः श्लोकं श्लोकान्। श्लोकः श्लोकं श्लोकान्। एतम् अभ्यासं स्वयं कर्तुं शक्नुवन्ति खलु सर्वे? अस्तु, समीचीनम्। एवमेव अग्रे अभ्यासः अस्ति स्त्रीलिङ्ग शब्दानां कृते, किन्तु वयम् अनन्तरं पठामः। प्रथमा विभक्ति क्षम्यतां द्वितीया विभक्ति पुल्लिङ्ग शब्दानां केचन अत्र अभ्यासाः सन्ति। अभ्यासः 87 वयं पाठाः। अधः पश्यन्तु, पठामः इति प्रयोगं कुर्मः। वयं पाठाः पठामः। किं परिवर्तनं कुर्वन्ति? वयं पाठान् पठामः। वयं मंत्राः पठामः। वयं मन्त्रान् पठामः। तृतीयं वाक्यं वदतु। एकक्षणं। वयं पठामः। आसावरी महोदया वदतु तृतीयं वाक्यं। वयं श्लोकान् पठामः। मंजुला महोदया वदतु चतुर्थं वाक्यं। वयम् अध्ययनं पठामः। पुनः वदतु। वयम् अध्ययनं पठामः। अध्ययनं न? वयम् अध्यायान् पठामः। अध्ययनं पठामः। कृतिका महोदय भवती वदतु पञ्चमं वाक्यं। वयं निबन्धान् पठामः। मीना रावल महोदय षष्ठं वाक्यं वदतु। वयम् अभ्यासान् पठामः। सुन्दरम्। स्वस्य उत्तरं संपन्नं। माइक म्यूट कुर्वन्तु। माइक म्यूट कर दीजिए। हाँ। मारिया महोदय अष्टमं वाक्यं वदतु। वयं नियमान् पठामः। सुन्दरं। वयं नियमान् पठामः। अनन्या महोदय दशमं वाक्यं वदतु। वयं कोशान् पठामः। अमित महोदय सप्तमं वाक्यं वदतु। वयं विषयान् पठामः। विषयान् पठामः। विषयान्। विषयान्। रश्मि महोदय नवमं वाक्यं वदतु। वयं ग्रन्थान् पठामः। सुन्दरं। ग्रन्थाः ग्रन्थान्। कोशाः। कोशः इत्युक्ते शब्दकोशः अमरकोशः इत्यादि ग्रन्थाः सन्ति। वयं कान् कान् पठामः इति प्रथमः अभ्यासः। पश्यामः अत्रापि द्वितीया विभक्तिः भवति। वयं पश्यामः। वयं कान् पश्यामः? वयं सिंहाः। तो
परिवर्तनम वयम सिंहान् पश्यामः भल्लुकाः वयम कान् पश्यामः वयं भल्लुकान् पश्यामः व्याघ्राः वयम कान् पश्यामः वयं व्याघ्रान् पश्यामः गजाः षष्ठं वाक्यं वयम कान् पश्यामः वयं गजान् पश्यामः मीनाः वयम कान् पश्यामः वयं मीनान् पश्यामः वयम मीनान् पश्यामः कर्तुं शक्नुवन्ति खलु अभ्यासं पूर्णं देखिए द्वितीया विभक्ति कुत्र कुत्र भवति पठामः पश्यामः पालयामः खादामि पिबामि उपरि दृष्टवन्तः खलु ये सब अवसर है कहाँ कहाँ द्वितीया होती है इन अवसरों को इन प्रसंगों को नोट कीजिए एतद अनुसारम अभ्यासम तथा प्रयोगम कुर्मः वयम पालयामः वयम कान् पालयामः प्रथमं वाक्यम वयं मयूरान् पालयामः तृतीयं वाक्यं वयम कान् पालयामः वयं कुरान् पालयामः हाँ षष्ठं वाक्यं वयम कान् पालयामः वयं पालयामः दशमं वाक्यं वयम कान् पालयामः वयं कुर्मान् पालयामः हाँ मयूरं जानन्ति सर्वे शुकं कुक्कुरं बिडालं जानन्ति खलु शशं जानन्ति शशः इत्युक्ते किं कः खरगोश शशा समीचीनम् मीन वृषभं जानन्ति वा वृषभः इत्युक्ते किं बैल मीनः अश्वः जानन्ति खलु कपोतं जानन्ति कपोतं ओ पंडिताः सन्ति सर्वे अपि कुर्मान् नहीं जानति कूर्मं जानन्ति कूर्मः इत्युक्ते कच्छपः कछुआ समीचीनम् पिकः इत्युक्ते कोयल पिकः कोयल कोकिलः पिकः नाम द्वयमस्ति कोयल काकः कृष्णः पिकः कृष्णः एकं सुभाषितमस्ति श्रुतवन्तः वा काकः कृष्णः पिकः कृष्णः को भेदः पिक काकयोः काकः अपि कृष्णः भवति काकः इत्युक्ते कौवा काकः कृष्णवर्णीयः भवति पिकः अपि कृष्णः भवति कः भेदः भेदः कः अस्ति कृष्णः काकः अस्ति कृष्णः पिकः अस्ति भेदः नास्ति पिक काकयोः कः भेदः कौवा और कोयल में क्या भेद है हाँ तर्हि अग्रिम पंक्ति मध्ये उत्तरमस्ति वसन्तकाले संप्राप्ते काकः काकः पिकः पिकः वसन्तकालः न आगच्छति तर्हि काकः अपि पिकः पिकः अपि काकः समानः भवति किन्तु यदा वसन्तकालः आगच्छति तदा काकः काकः भवति पिकः पिकः किमर्थं वसन्तकाले वसन्तकालः आगच्छति तदा पिकः सुमधुरं गायति सः वदति तदा ज्ञानं भवति एषः पिकः काकः यदा वदति तदा ज्ञानं भवति एषः काकः मनुष्यस्य अपि वचनं यावत् पर्यन्तं मौनम् अस्ति सः न वदति तावत् पर्यन्तं ज्ञानं नास्ति एषः ज्ञानी अस्ति पंडितः अस्ति अथवा अज्ञः अस्ति विशिष्टः अस्ति अथवा साधारणः अस्ति सभ्यः अस्ति अथवा असभ्यः अस्ति अस्माकं वाणी द्वारा अस्माकं व्यवहार द्वारा अस्माकं प्रयोग द्वारा ज्ञानं भवति अतः वयं सर्वे अपि उत्तमम् अभ्यासं कुर्मः उत्तमम् अभ्यासं कृत्वा स्वस्य परिचयं दद्मः अस्तु अत्रैव वयं पाठं सम्पन्नं कुर्मः पूर्णं कुर्मः सर्वे उत्तमरूपेण पठन्ति पश्यामः पालयामः
आनयामः एवं प्रयोगाः सन्ति। एतम अभ्यासं वयं पूर्णं कुर्मः। इस अभ्यास को 88 अत्र पर्यन्तम् अभ्यास लेखनं पूर्णं कुर्मः। एकवारं पाठः सम्पन्नः अस्ति, किन्तु पुनरपि किञ्चित् पुनरावर्तनम् अहं कारयामि। अतः लिखितवन्तः सन्ति ते अग्रे अपि लेखितुं शक्नुवन्ति, पठितवन्तः सन्ति ते अग्रे अपि पठितुं शक्नुवन्ति, किन्तु येषां लेखनम् अवशिष्टमस्ति ते अत्र पर्यन्तं पूर्णं कुर्वन्तु। समीचीनम्। अन्यः कोऽपि प्रश्नः अस्ति वा? पाठसम्बन्धी स्पष्टता नास्ति तादृशः? सर एक आचार्य महोदय प्रश्न है। एकमेकं पृच्छतु। सर्वे एकशः पृच्छन्ति तर्हि श्रवणं न भवति। मीना महोदय पृच्छतु। आचार्य महोदय आनयामः मतलब किम्? आनयामः नयति। आनयामः लगे वयं। नयति इत्युक्ते ले जाता है। नयति, नयतः, नयन्ति। अहम नयामि, आवाम नयावः, वयं नयामः। आनयामि विपरीतम, ले आता हूँ, लाता हूँ। नयामि ले जाता हूँ, आनयामि लाता हूँ। उत्तम पुरुषे बहुवचने किं भवति? आनयाम इत्युक्ते वयम् आनयामः। वयम् आनयामः। कः अर्थः? इसका अर्थ क्या होगा? वयम् आनयामः, हम लेकर आते हैं। हम सब लेके आते हैं। सब लेके आते। हम लाते हैं। हम क्या क्या लाते हैं इति उत्तराणि वदन्तु। हाँ, मारियाम। सर वयम पाठम पठामः, इसका प्रश्न क्या होगा? वयम कम पठामः। कम। यूयम किम पठरः। कम पठामः। और यूयम क्या डालने का? यूयम। हाँ, अस्तु अस्तु। हाँ, यूयम कम पठथ। कम पठत, वो समझा। अभी वयम पाठम पठामः बोला तो यूयम क्या होगा? कम पठामः। पठथ, पठथ, त्वं पठसि, युवां पठथः, मुझे वो कम ही चाहिए था, पठथ। अनुस्वार डालने का ना उधर। हाँ, अनुस्वार सत्य। सर थैंक यू सर, हाँ, धन्यवाद। स्वागतम। हाँ, तिष्ठतु। प्रवीणा महोदय थोड़ा धैर्य। प्रवीणा महोदय थोड़ा धैर्य रखिए। एक मिनट, एक का वाक्य पूरा होने दीजिए, फिर बोलिए। आपको मैं सुन रहा हूँ मैं। एक मिनट, एक बोल ले उसके बाद। हाँ, आपका पूरा हुआ मारिया महोदय? आम आचार्य। हाँ, ठीक है। अब वदतु प्रवीणा महोदय। एक बार बोलते आप सुनाई देता है मुझे। एक बार बोलते आप सुनाई देता है। गर्भवती महिला को क्या बोलते हैं संस्कृत में? संस्कृत शब्द अस्ति, गर्भवती महिला संस्कृत शब्द अस्ति। गर्भवती और महिला दोनों शब्द संस्कृत के ही है। अस्तु, तर्हि अन्यः प्रश्नः अस्ति वा कस्यचित्? शान्तिमन्त्रं वदामः, वर्गं सम्पन्नं। हाँ, अस्ति वा प्रश्नः? हाँ, शान्तिमन्त्रं वदामः, वर्गं सम्पन्नं कुर्मः। प्रथमां पङ्क्तिम् अहं वदामि, सर्वे माइक म्यूट कुर्वन्तु। माइक सर्वेपि म्यूट कुर्वन्तु कृपया। प्रथमां पङ्क्तिम् अहं वदामि, भवन्तः शृण्वन्तु। प्रथमपङ्क्तिम्। अनन्तरं पूर्णं श्लोकं, पूर्णं प्रार्थनां मया सह वदन्तु। ओम सर्वे भवन्तु सुखिनः। ओम सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः
शान्तिः। सर्वेभ्यो नमः। यदा प्रार्थनां वदामः मध्ये माइक अनम्यूट न कुर्मः।